श्री अमरनाथ स्तोत्रम। आज हम आप सभी भक्तों के लिए लेकर आए हैं देवों के देव महादेव का प्रचंड शक्तिशाली श्री अमरनाथ शिव स्तोत्र। जो भी भक्त इसे भाव भक्ति से नित्य श्रवण करता है उसके जीवन से सभी प्रकार के संकटों का, विपत्तियों का और घोर दरिद्रता का नाश हो जाता है और जीवन में सौभाग्य का उदय होता है। वह भक्त बाबा अमरनाथ की कृपा का पात्र हो जाता है। एक बार माँ भगवती ने भगवान श्री शिव से पूछा कि हे महादेव, आप अजर और अमर कैसे बने? तब भगवान सदाशिव ने कहा कि हे देवी, मैंने अमर कथा का पान किया है जिससे मैं आज भी अजर और अमर हूँ। तब माँ पार्वती ने कहा कि मैं भी उस पावन कथा का पान करना चाहती हूँ। तब भगवान भोलेनाथ माता पार्वती को लेकर अमरनाथ की पावन गुफा में पहुँचे और वहाँ पर जाकर के इन्होंने पावन अमर कथा का रसास्वादन माँ भगवती पार्वती को कराया। तभी से भगवान सदाशिव का नाम अमरनाथ पड़ गया, क्योंकि भगवान शिव अजर और अमर हैं। तो आइए भगवान शिव के इस पावन स्तोत्र का श्रवण करते हैं। अथ श्री अमरनाथ शिव स्तोत्रम्। भागीरथी सलिल सांद्र जटा कलापम शीतांशु कांति रमणीय विशाल भालम कर्पूर दुग्ध हिमहंस निवं सुतोजं नित्यं भजाम्यमरनाथमहं दयालुं गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुं गन्धर्वयक्षरसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिसंश्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुं व्योमानिलानलजलावनिसोमसूर्या होत्रिभिरष्टतनुभिर्जगदेकनाथा यष्टित्यतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेय दुर्गम गुहासु सदा वसन्तं श्रीमद्गजानन विराजित दक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुं वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः शक्यं समाकलयितुं न यदीयरूपं तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुं आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्वयैकं षष्टिस्थितिप्रलयनीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुं। हे पार्वतीश वृषभध्वज शूलपाणे हे नीलकण्ठ मदनान्तक शुभ्रमूर्ते हे भक्तकल्पतरुरूप सुखैक सिन्धो मां पाहि पाहि भवतो मरनाथ नित्यम्। भागीरथी सलिल सांद्र जटा कलापम शीतांशु कांति रमणीय विशाल भालम कर्पूर दुग्ध हिमहंस निवं सुतोजं नित्यं भजाम्यमरनाथमहं दयालुं गौरीपतिं पशुपतिं वरदं त्रिनेत्रं। भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुं। गन्धर्वयक्षरसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिसंश्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुं। व्योमानिलानलजलावनिसोमसूर्या होत्रिभिरष्टतनुभिर्जगदेकनाथः यष्टित्यतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं। शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालये दुर्गमगुहासु सदा वसन्तं श्रीमद्गजानन विराजित दक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुं। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः शक्यं समाकलयितुं न यदीयरूपं तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुं। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्वयैकं षष्टिस्थितिप्रलयनीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुं। हे पार्वतीश वृषभध्वज शूलपाणे हे नीलकण्ठ मदनान्तक शुभ्रमूर्ते हे भक्तकल्पतरुरूप सुखैक सिन्धो मां पाहि पाहि भवतो मरणाथ नित्यम्। भागीरथी सलिल सान्द्र जटाकलापं शीतांशुकान्तिरमणीय विशालभालं कर्पूरदुग्धहिमहंसनिभं सुतोजं नित्यं भजाम्यमरनाथमहं दयालुं। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुं। गन्धर्वयक्षरसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिसंश्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुं। व्योमानिलानलजलावनिसोमसूर्या होत्रिभिरष्टतनुभिर्जगदेकनाथः यष्टित्यतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं। शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालये दुर्गमगुहासु सदा वसन्तं श्रीमद्गजानन विराजित दक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुं। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः शक्यं समाकलयितुं न यदीयरूपं तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुं। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्वयैकं षष्टिस्थितिप्रलयनीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुं। हे पार्वतीश वृषभध्वज शूलपाणे हे नीलकण्ठ मदनान्तक शुभ्रमूर्ते हे भक्तकल्पतरुरूप सुखैक सिन्धो मां पाहि पाहि भवतो मरणाथ नित्यम्। भागीरथी सलिल सान्द्र जटाकलापं। शीतांशुकान्तिरमणीयविशालभालं कर्पूरदुग्धहिमहंसनिवंसतोजं नित्यं भजाम्यमरनाथमहं दयालुं। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुं। गन्धर्वयक्षरसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिसंश्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुं। व्योमानिलानलजलावनिसोमसूर्या होत्रिभिरष्टतनुभिर्जगदेकनाथः यष्टित्यतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं। शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालये दुर्गमगुहासु सदा वसन्तं श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुं। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः शक्यं समाकलयितुं न यदीयरूपं तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुं। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्यैकं षष्टिस्थितिप्रलयनीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुं। हे पार्वतीश वृषभध्वजशूलपाणे हे नीलकण्ठमदनान्तकशुभ्रमूर्ते हे भक्तकल्पतरुरूपसुखैकसिन्धो मां पाहि पाहि भवतो मरणाथ नित्यम्। भागीरथी सलिलसान्द्रजटाकलापं शीतांशुकान्तिरमणीयविशालभालं कर्पूरदुग्धहिमहंसनिवंसतोजं नित्यं भजाम्यमरनाथमहं दयालुं। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुं। गन्धर्वयक्षरसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिसंश्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुं। व्योमानिलानलजलावनिसोमसूर्या होत्रिभिरष्टतनुभिर्जगदेकनाथः यष्टित्यतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं। शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालये दुर्गमगुहासु सदा वसन्तं श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुं। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः शक्यं समाकलयितुं न यदीयरूपं तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुं। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्यैकं षष्टिस्थितिप्रलयनीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुं। हे पार्वतीश वृषभध्वज शूलपाणे, हे नीलकंठ मदनांतक शुभ्रमूर्ते, हे भक्त कल्प तरु रूप सुखैक सिंधो, मां पाहि पाहि भवतो मरणाथ नित्यम। भागीरथी सलिल सांद्र जटा कलापम, शीतांशु कांति रमणीय विशाल भालम, कर्पूर दुग्ध हिमहंस निभं सुतोजं, नित्यं भजाम्यमरनाथमहं दयालुं। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं, भूताधिपं सकललोकपतिं सुरेशं, शार्दूलचर्मचितिभस्मविभूषिताङ्गं, नित्यं भजाम्यमरनाथमहं दयालुं। गन्धर्वयक्षरसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः, सर्वत्र सर्वहृदयैकनिवासिनं तं, नित्यं भजाम्यमरनाथमहं दयालुं। व्योमानिलानलजलावनि सोम सूर्या, होत्रिभिरष्टतनुभिर्जगदेकनाथा, यष्टित्यतीह जनमङ्गलधारणाय, तं प्रार्थयाम्यमरनाथमहं दयालुं। शैलेन्द्रतुङ्गशिखरे गिरिजा समेतं, प्रालेय दुर्गम गुहासु सदा वसन्तं, श्रीमद्गजानन विराजित दक्षिणाङ्कं, नित्यं भजाम्यमरनाथमहं दयालुं। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः, शक्यं समाकलयितुं न यदीयरूपं, तं भक्तिभावसुलभं शरणं नतानां, नित्यं भजाम्यमरनाथमहं दयालुं। आद्यन्तहीनमखिलाधिपतिं गिरीशं, भक्तप्रियं हितकरं प्रभुमद्वयैकं, षष्टिस्थितिप्रलयनीलमनन्तशक्तिं, नित्यं भजाम्यमरनाथमहं दयालुं। हे पार्वतीश वृषभध्वज शूलपाणे, हे नीलकंठ मदनांतक शुभ्रमूर्ते, हे भक्त कल्प तरु रूप सुखैक सिंधो, मां पाहि पाहि भवतो मरणाथ नित्यम। भागीरथी सलिल सांद्र जटा कलापम, शीतांशु कांति रमणीय विशाल भालम, कर्पूर दुग्ध हिमहंस निभं सुतोजं, नित्यं भजाम्यमरनाथमहं दयालुं। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं, भूताधिपं सकललोकपतिं सुरेशं, शार्दूलचर्मचितिभस्मविभूषिताङ्गं, नित्यं भजाम्यमरनाथमहं दयालुं। गन्धर्वयक्षरसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः, सर्वत्र सर्वहृदयैकनिवासिनं तं, नित्यं भजाम्यमरनाथमहं दयालुं। व्योमानिलानलजलावनि सोम सूर्या, होत्रिभिरष्टतनुभिर्जगदेकनाथा, यष्टित्यतीह जनमङ्गलधारणाय, तं प्रार्थयाम्यमरनाथमहं दयालुं। शैलेन्द्रतुङ्गशिखरे गिरिजा समेतं, प्रालेय दुर्गम गुहासु सदा वसन्तं, श्रीमद्गजानन विराजित दक्षिणाङ्कं, नित्यं भजाम्यमरनाथमहं दयालुं। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः, शक्यं समाकलयितुं न यदीयरूपं, तं भक्तिभावसुलभं शरणं नतानां, नित्यं भजाम्यमरनाथमहं दयालुं। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्वयैकं षष्टिस्थितिप्रलयनीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुं। हे पार्वतीश वृषभध्वज शूलपाणे, हे नीलकंठ मदनान्तक शुभ्रमूर्ते, हे भक्तकल्पतरुरूप सुखैक सिन्धो, मां पाहि पाहि भवतो मरणाथ नित्यम्। भागीरथी सलिल सान्द्र जटाकलापं शीतांशुकान्तिरमणीय विशालभालं कर्पूरदुग्धहिमहंसनिभं सुतोजं नित्यं भजाम्यमरनाथमहं दयालुं। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुं। गन्धर्वयक्षरसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिसंश्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुं। व्योमानिलानलजलावनिसोमसूर्या होत्रिभिरष्टतनुभिर्जगदेकनाथा यष्टित्यतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं। शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेय दुर्गम गुहासु सदा वसन्तं श्रीमद्गजानन विराजित दक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुं। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः शक्यं समाकलयितुं न यदीयरूपं तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुं। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्वयैकं षष्टिस्थितिप्रलयनीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुं। हे पार्वतीश वृषभध्वज शूलपाणे, हे नीलकंठ मदनान्तक शुभ्रमूर्ते, हे भक्तकल्पतरुरूप सुखैक सिन्धो, मां पाहि पाहि भवतो मरणाथ नित्यम्। भागीरथी सलिल सान्द्र जटाकलापं शीतांशुकान्तिरमणीय विशालभालं कर्पूरदुग्धहिमहंसनिभं सुतोजं नित्यं भजाम्यमरनाथमहं दयालुं। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुं। गन्धर्वयक्षरसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिसंश्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुं। व्योमानिलानलजलावनिसोमसूर्या होत्रिभिरष्टतनुभिर्जगदेकनाथा यष्टित्यतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं। शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेय दुर्गम गुहासु सदा वसन्तं श्रीमद्गजानन विराजित दक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुं। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः शक्यं समाकलयितुं न यदीयरूपं तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुम्। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्यैकं षष्टिस्थितिप्रलयनीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुम्। हे पार्वतीश वृषभध्वज शूलपाणे हे नीलकण्ठ मदनान्तक शुभ्रमूर्ते हे भक्तकल्पतरुरूप सुखैक सिन्धो मां पाहि पाहि भवतो मरणाथ नित्यम्। भागीरथी सलिल सान्द्र जटाकलापं शीतांशुकान्तिरमणीय विशालभालं कर्पूरदुग्धहिमहंसनिभं सुतोजं नित्यं भजाम्यमरनाथमहं दयालुम्। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुम्। गन्धर्वयक्षरसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिसंश्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुम्। व्योमानिलानलजलावनिसोमसूर्या होत्रिभिरष्टतनुभिर्जगदेकनाथः यष्टित्यतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुम्। शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालये दुर्गम गुहासु सदा वसन्तं श्रीमद्गजानन विराजित दक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुम्। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः शक्यं समाकलयितुं न यदीयरूपं तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुम्। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्यैकं षष्टिस्थितिप्रलयनीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुम्। हे पार्वतीश वृषभध्वज शूलपाणे हे नीलकण्ठ मदनान्तक शुभ्रमूर्ते हे भक्तकल्पतरुरूप सुखैक सिन्धो मां पाहि पाहि भवतो मरणाथ नित्यम्। भागीरथी सलिल सान्द्र जटाकलापं शीतांशुकान्तिरमणीय विशालभालं कर्पूरदुग्धहिमहंसनिभं सुतोजं नित्यं भजाम्यमरनाथमहं दयालुम्। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुम्। गन्धर्वयक्षरसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिसंश्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुम्। व्योमानिलानलजलावनिसोमसूर्या होत्रिभिरष्टतनुभिर्जगदेकनाथः यष्टित्यतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुम्। शैलेन्द्र तुंग शिखरे गिरिजा समेतं प्रालये दुर्गम गुहासु सदा वसन्तं श्रीमद्गजानन विराजित दक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुं। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः शक्यं समाकलयितुं न यदीयरूपं तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुं। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्यैकं षष्टिस्थितिप्रलयनीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुं। हे पार्वतीश वृषभध्वज शूलपाणे हे नीलकण्ठ मदनान्तक शुभ्रमूर्ते हे भक्तकल्पतरुरूप सुखैक सिन्धो मां पाहि पाहि भवतो मरणाथ नित्यम्। भागीरथी सलिल सान्द्र जटाकलापं शीतांशुकान्तिरमणीय विशालभालं कर्पूरदुग्धहिमहंसनिभं सुतोजं नित्यं भजाम्यमरनाथमहं दयालुं। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुं। गन्धर्वयक्षरसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिसंश्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुं। व्योमानिलानलजलावनिसोमसूर्या होत्रिभिरष्टतनुभिर्जगदेकनाथा यष्टितिः जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं। शैलेन्द्र तुंग शिखरे गिरिजा समेतं प्रालये दुर्गम गुहासु सदा वसन्तं श्रीमद्गजानन विराजित दक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुं। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः शक्यं समाकलयितुं न यदीयरूपं तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुं। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्यैकं षष्टिस्थितिप्रलयनीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुं। हे पार्वतीश वृषभध्वज शूलपाणे हे नीलकण्ठ मदनान्तक शुभ्रमूर्ते हे भक्तकल्पतरुरूप सुखैक सिन्धो मां पाहि पाहि भवतो मरणाथ नित्यम्। भागीरथी सलिल सान्द्र जटाकलापं शीतांशुकान्तिरमणीय विशालभालं कर्पूरदुग्धहिमहंसनिभं सुतोजं नित्यं भजाम्यमरनाथमहं दयालुं। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुं। गन्धर्वयक्षरसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिसंश्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुं। व्योमानिलानलजलावनि सोम सूर्य होत्रिभिरष्टतनुभिर्जगदेकनाथः यष्टित्यतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुम्। शैलेन्द्रतुङ्गशिखरे गिरिजा समेतं प्रालये दुर्गम गुहासु सदा वसन्तं श्रीमद्गजानन विराजित दक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुम्। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः शक्यं समाकलयितुं न यदीयरूपं तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुम्। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्वयैकं षष्टिस्थितिप्रलयनीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुम्। हे पार्वतीश वृषभध्वज शूलपाणे हे नीलकण्ठ मदनान्तक शुभ्रमूर्ते हे भक्तकल्पतरुरूप सुखैक सिन्धो मां पाहि पाहि भवतो मरणाथ नित्यम्। भागीरथी सलिल सान्द्र जटाकलापं शीतांशुकान्तिरमणीय विशालभालं कर्पूरदुग्धहिमहंसनिभं सुतोजं नित्यं भजाम्यमरनाथमहं दयालुम्। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुम्। गन्धर्वयक्षरसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिसंश्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुम्। व्योमानिलानलजलावनि सोम सूर्य होत्रिभिरष्टतनुभिर्जगदेकनाथः यष्टित्यतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुम्। शैलेन्द्रतुङ्गशिखरे गिरिजा समेतं प्रालये दुर्गम गुहासु सदा वसन्तं श्रीमद्गजानन विराजित दक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुम्। वाग्बुद्धिचित्तकरणैश्च तपोभिरुग्रैः शक्यं समाकलयितुं न यदीयरूपं तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुम्। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्वयैकं षष्टिस्थितिप्रलयनीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुम्। हे पार्वतीश वृषभध्वज शूलपाणे हे नीलकण्ठ मदनान्तक शुभ्रमूर्ते हे भक्तकल्पतरुरूप सुखैक सिन्धो मां पाहि पाहि भवतो मरणाथ नित्यम्। भागीरथी सलिल सान्द्र जटाकलापं शीतांशुकान्तिरमणीय विशालभालं कर्पूरदुग्धहिमहंसनिभं सुतोजं नित्यं भजाम्यमरनाथमहं दयालुम्। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुम्। गन्धर्व यक्षरसुर किन्नर सिद्ध संघै संस्तूयमान संश्रुतिपूत मन्त्रैः सर्वत्र सर्वहृदयैक निवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुम्। व्योमानिलानल जलावनि सोम सूर्य होत्रिभिरष्टतनुभिर्जगदेकनाथा यष्टित्यतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुम्। शैलेन्द्र तुंग शिखरे गिरिजा समेतं प्रालये दुर्गम गुहासु सदा वसन्तं श्रीमद्गजानन विराजित दक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुम्। वाग्बुद्धिचित्तकर्णैश्च तपोभिरुग्रैः शक्यं समाकलयितुं न यदीयरूपं तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुम्। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तप्रियं हितकरं प्रभुमद्यैकं षष्टिस्थितिप्रलयनीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुम्। हे पार्वतीश वृषभध्वज शूलपाणे हे नीलकण्ठ मदनान्तक शुभ्रमूर्ते हे भक्तकल्पतरुरूप सुखैक सिन्धो मां पाहि पाहि भवतो मरणाथ नित्यम्।